हृदयेभ्यो नमाविक्षेणकेभ्यो नमाविजन्वत्केभ्यो नमामिर्हदेभ्यो नमामिवत्केभ्यः येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनामवत् या ते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया वरुणजीवसे इमानं रुद्राय तपसे कमग्निमे क्षेत्रीराय प्रभरामहे मतिं यदा नश्यमशद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनो मयस्मृति क्षेत्रीराय नमसा विधेमते यच्चं च यश्च मनुराय चे पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमतमानोर्भगन्मानौक्षन्तमतमानौक्षितम् मानो बलिपितरं मोदमातरं प्रियामानस्तनो रुद्रवीर्षः मानस्तोके तनये